श्री वेंकटेश स्तोत्र। ओम व्यंकटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शैशाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्राकारः पुरातन रमानाथो महीभर्ता मधुरः पुरुषोत्तमा चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपति अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणो सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणि इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पः पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यैराजसन्मानं भुक्तिमुक्तिः फलप्रदम् विष्णोर्लोकैकसोपानौ सर्वदुःखैकनाशनम् सर्वैश्वर्यं प्रदं नॄणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाभूतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु।